ओम श्री परमात्मने नमः। गीताभ्यासे 11-52 सुदुर्दर्शमिदं रूपम्। श्री भगवान उवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम। सुदुर्दर्शम् इदं रूपं दृष्टवान् असि यत् मम। देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः देवाः अपि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। वाक्यांशशः विश्लेषणम्। अनुक्रमाङ्काः कर्तृपदीयाः कर्मपदीयाः अन्यसुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः। श्रीभगवान् उवाच त्वं यत् इदं रूपं मम दृष्टवान् असि तत् इदं रूपं सुदुर्दर्शम् अस्ति. In 2a, the subject word tvam is inherent to the verb asi. In 2b, the subject phrase tat idam rupam and also the verb asti both are implicit. Devaha asya rupasya darshanakankshinaha api nityam vartante. अन्वयशः शब्दाभ्यासः। श्री भगवान उवाच श्री भगवान श्री भगवत विशेषणम्। अत्र पुल्लिङ्गं प्रथमा एकवचनं। श्रीमाञ्च असौ भगवाञ्च इति श्री भगवान मध्यमपदलोपि द्वन्द्वः। श्रीमान् श्रीमत् विशेषणम्। अत्र पुल्लिङ्गं प्रथमा एकवचनं। श्री प्लस मत् श्री ग्लोरी स्त्रीलिङ्गम्। भगवान भगवत विशेषणम्। अत्र पुल्लिङ्गं प्रथमा एकवचनं। भगवत भगः रेडियंस हेलो। उवाच वच धातोः लिटि प्रथमपुरुषः एकवचनं। वच वचं परिभाषणे टू स्पीक टू टेल टू टॉक अदादिः द्वितीयगणीयः परस्मैपदी द्विकर्मकः अनिट्। यत् इदं रूपं दृष्टवान् असि। यत् सर्वनाम। अत्र नपुंसकलिङ्गं द्वितीया एकवचनम्। इदं सर्वनाम। अत्र नपुंसकलिङ्गं द्वितीया एकवचनं। मम अस्मत् षष्ठी एकवचनं। रूपं रूप फॉर्म काउंटेनेंस नपुंसकलिङ्गं द्वितीया एकवचनं। दृष्टवान् दृष् धातोः क्तवत् विशेषणं दृष्टवत्। अत्र पुल्लिङ्गं प्रथमा एकवचनं। दृश् दृशिर् प्रेक्षणे टू सी टू लुक भ्वादिः प्रथमगणीयः परस्मैपदी सकर्मकः अनिट्। असि अस् धातोः लटि मध्यमपुरुषः एकवचनं। अस् असङ् भुवि टू बी टू एक्जिस्ट अदादिः द्वितीयगणीयः परस्मैपदी अकर्मकः सेट्। तत् इदं रूपं सुदुर्दर्शम् अस्ति। तत् सर्वनाम। अत्र नपुंसकलिङ्गं प्रथमा एकवचनं। सुदुर्दर्शं सुदुर्दर्श विशेषणम्। अत्र नपुंसकलिङ्गं प्रथमा एकवचनं। दुष्करः दर्शः यस्य सः दुर्दर्शः हार्ड टू बिहोल्ड। अतिशयेन दुर्दर्शः सुदुर्दर्शः दृश् भावे घय अवलोकनं सीइंग इति मेदिनी। अस्ति अस् धातोः लटि प्रथमपुरुषः एकवचनम्। अस् असङ् भुवि टू बी टू एक्जिस्ट अदादिः द्वितीयगणीयः परस्मैपदी अकर्मकः सेट्। अस्य रूपस्य देवाः अपि नित्यं दर्शनकाङ्क्षिणः वर्तन्ते। अस्य इदं सर्वनाम। अत्र नपुंसकलिङ्गं षष्ठी एकवचनं। रूपस्य रूप फॉर्म काउंटेनेंस नपुंसकलिङ्गं षष्ठी एकवचनं। देवाः देव गॉड और डिवाइन विशेषणम्। अत्र पुल्लिङ्गं प्रथमा बहुवचनम्। अपि ऑल्सो अव्ययं नित्यं ऑलवेज अव्ययं। दर्शनकाङ्क्षिणः दर्शनकाङ्क्षिन् विशेषणम्। अत्र पुल्लिङ्गं प्रथमा बहुवचनं। दर्शनस्य काङ्क्षा दर्शनकाङ्क्षा। दर्शनकाङ्क्षा अस्य अस्ति इति
दर्शनकाङ्क्षी दर्शनस्य दर्शन नपुंसकलिङ्गं षष्ठी एकवचनं दर्शन adjective दृश् ल्युट् seeing looking at the end of components देवदर्शन धर्मदर्शन showing exhibiting demonstrating teaching भागवत धर्मदर्शना एव महाभागवताः दर्शनम looking at seeing observing sight vision that is the most appropriate meaning here कांक्षा स्त्रीलिंगम प्रथमा एकवचनम कांक्षा कांक्ष अ विश डिजायर वर्तन्ते वृद्ध धातोः लटि प्रथमपुरुषः बहुवचनं वृत् वृतुं वर्तने टू बी टू हैपन टू बी प्रेजेंट वादिः प्रथमगणीयः आत्मनेपदी अकर्मकः सेट अन्वयार्थः ओवरऑल मीनिंग श्री भगवान उवाच द ब्लेसेड लॉर्ड सेड यत् इदं मम रूपं दृष्टवान् असि दिस फॉर्म ऑफ माइन which you have seen tat idam rupam sudurdarsham asti that form is very difficult to see asya rupasya devaha api nityam darshanakangshinah vartante even the gods are ever desirous of a vision of this form छंदो विश्लेषणम सुदूरदर्शमिदं रूपम अष्टाक्षराणि मिदं रू एतेषां मात्राः एका द्वे द्वे दृष्टवान् असि यन्मम अष्टाक्षराणि सियन्म एतेषां मात्राः एका द्वे एका देवा अप्यस्य रूपस्य अष्टाक्षराणि स्य रूपस्य एतेषां मात्राः एका द्वे द्वे नित्यं दर्शनकाङ्क्षिणः अष्टाक्षराणि न काङ्क्षि एतेषां मात्राः एका द्वे एका अस्मिन् एकादशाध्याये 52तमे श्लोके अनुष्टुप् छन्दः स्वाध्यायः नोट्स् ऑफ स्टडी इन वाक्यांशशः विश्लेषणं one would notice so many words that are implicit. So this श्लोकः just 32 letters becomes a specimen of economy of not only words, even of letters in Sanskrit. What were the compound words? Sudurdarsham and Darshanakankshina. Actually, word Rupasya can also be kept implicit. So only 29 letters. Just try translation into your language and check whether it can be more brief than this shloka. In Gita, beautiful crisp translation in Marathi in the same meter by Acharya Vinoba. Exactly 32 letters. हे पाहिले सतू माझे अति दुर्लभ दर्शन आशाची राखुनी ज्याची झुरती नित्य देवही देवाः would be nityam darshanakangshinah, ever desirous of a vision of that form, either because their wish is never fulfilled or because they never feel satisfied. We may rather grant them the latter thought, that they never feel satisfied. This thought of never feeling satisfied has been expressed by Arjuna also earlier. See, Vistarena Atmano Yogam Vibhutincha Janardana Bhuya Kathaya Truptirhi Shunvato Nasti Me Mritam Truptihi Na Asti. I am never satisfied. Tell me again, I pray, about the fullness of thy power and thy glory, for I feel that I am never satisfied when I listen to thy immortal words. There is a beautiful shloka, a eulogy about Mahabharatam, where also it is mentioned that the saints and sages are never satisfied, listening to the stories again and again, day in and day out. The shloka is Parasharyavachas sarojamamalam Gitarthagandhotkatam Nanakhyanaka-kesaram harikatha sambodhana bodhitam Loke sajjana shatpadairaharaha pepiyamanam muda Bhuyad bharata pankajam kalimala pradbhausena shreyase. The speech or composition of Parashara is a blemishless lotus. The nectar of the lotus is being drunk
day after day, repetitively and joyously by gentlemen in the world who are like the honeybees. The lotus is overwhelming due to the fragrance of Gita Artha. The lotus is having innumerable episodes or short stories which are like the filaments of a lotus flower. The lotus has become vibrant, exciting due to the story biography of Hari and also by his advice. See the mention, the nectar of the lotus is being drunk day by day, day after day, repetitively and joyously by gentlemen in the world who are like honeybees. I love memorizing, reciting and studying Gita any number of times, repetitively, endlessly, without feeling satisfied, never feeling satisfied. I relish the nectar of Sri Krishna's advice. Shubhamastu.